ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच। जयायसि चेत् कर्मणस्ते मतः बुद्धिर्जनार्दन, तत्किं कर्माणि घोरे मां नियोजयसि केशव। व्यामिश्रणेव वाक्येन बुद्धिं मोहयसीव मे, तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयात्। श्रीभगवानुवाच। लोकेऽस्मिन् द्विविधा निष्ठा पुरो प्रोक्ता मया नघ, ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम्। न कर्मणामनरम्भानेष्कर्म्यं पुरुषोऽश्नुते, न च सन्न्यासनादेव सिद्धिं समाधिगच्छति। न हि कश्चित् क्षणमपि तिष्ठत्यकर्मकृत्, कारयेत् यवसः कर्मः सर्वः प्रकृतिर्गुणे। कर्मेन्द्रियाणि संयम्य यास्ते मानसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियमारभतेऽर्जुन, कर्मेन्द्रियकर्मयोगमसक्ता सा विशिष्यते। नियतं कुरु कर्म त्वं कर्म जयाय कर्मणा, शरीरायात्रापि च ते न प्रसीदेद कर्मणा। यज्ञात् तत्कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धना, तदार्थं कर्म कौन्तेय मुत्सङ्गः समाचर। सह प्रज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति, अनेन प्रसविषयध्वमेश योऽस्त्विष्टकामधुक्। देवानां भावो यतानेन ते देवा भावयन्तु वा, परस्परं भावयन्तः श्रेया परमवाप्स्यथ। इष्टान् भोगानि भूदेवा दास्यन्ते यज्ञभाविता, तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव स। यज्ञशिष्टाः सिनासन्तो मुच्यन्ते सर्वकिल्वसे, भुञ्जते ते त्वघं पाप ये पचन्त्यात् कर्मणात्। अनाद्भवति भूतानि पर्जन्यादन्नसम्भवा, यज्ञाद्भवति पर्जन्यो यज्ञः कर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्, तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एव प्रवृत्तिं चक्रं नानुवर्तयत्यः, घायोरिन्द्रियारामो मोघं पार्थ स जीवति। यस्त्वात्ममरतिरेव स्यादात्मतृप्तश्च मानवा, आत्मन्येव स सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नैकृतेनेह कश्चन, न चास्य सर्वभूतेषु कश्चिदर्थप्यपाश्रियम्। तस्माद् सक्ता सततं कार्यं कर्म समाचर, असक्तो याचरन् कर्म परमाप्नोति पुरुषः। कर्मण्येव हि संसिद्धिम् अस्थिता जनकादया, लोकसङ्ग्राहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यादाचरति श्रेष्ठस्तत्त्वदेव जना, सा यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन,
नानवाप्तमवाव्याप्तं वरत एव न कर्मणि यदि अय्यं न वर्तेयं जातो कर्मण्यतन्द्रिता मम व्रतमानुवर्तन्ते मनुष्यः पार्थ सर्वशाम् उत सीदेयुर्मे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कृतस्यामुम् उपहान्यामि मां प्रजः सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिर्भेदं जनयत्यज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणां विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कृताहमिति मन्यते तत्त्वावित्तो महाबाहो गुणकर्मविभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणासम्मूढा सज्जते सजन्ते गुणकर्मसु तान् कृष्णविदो मन्दन् कृतस्नविन् विचालये मयि सर्वाणि कर्माणि सन्न्यास्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युधस्वाविगतज्वरा ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतद्भयासूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तन्विधिनाष्टचेतसा सदृशं चेष्टते स्वास्या प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यते इन्द्रियस्यार्थे रोगद्वेषो व्यवस्थितो तयो न वशमागच्छेतो यास्या परिपन्थिनो श्रेयान् स्वधर्मो विगुणा परधर्मा स्वनुतिष्ठिता स्वधर्मे निधनं श्रेयः परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषा अनिच्छानपि वासृण्ये अबलादिव नियोजिता श्रीभगवान् उवाच कामेषु क्रोधेषु रजोगुणसमुद्भवा महासनो महापापमा विद्धेन महीवैरिणां धूमेनाव्रियते वह्निर्यथादृशो मलिन च यथोलावेनावृतो गर्वस्तथा तेनद्मावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कुन्तेया दुष्पूरेण नालेन च इन्द्रियाणि मनोर्बुद्धिरसाधिष्ठानमुच्यते एतिरविमोहन्ते सा ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादो नियम्मा भरतश्रव पापमानं प्रजहीयोनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि प्राण्याहुरिन्द्रियेभ्यः परं मनसस्तु परा बुद्धिर्यो बुद्धे परस्तु सा एवं बुद्धि परं बुद्ध्वा संस्तभ्यात्मनामात्मना जहि शत्रु महाबाहो कामरूपं दुराशदम् ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। भगवान् लक्ष्मी नारायणम् अर्पणम् मम।